श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभम् तमप्रमेयं ददृशुः पर्वते वानरर्षभम् इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभम् दुधुवे च रोमाणि चकम्पे चाचलोपमः दुधुवे च रोमाणि चकम्पे चाचलोपमः ननादसु महानादम् समहानिवतो यदः ननादसु महानादम् समहानिवतो यदः दुदुवे च रोमाणि चकम्पे चाचलोपमः ननादसु महानादम् समाहादिवयो यदः आनुपूर्वेण वृत्तं च लाङ्गूलं रोमभिश्चितम् आनुपूर्वेण वृत्तं च लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् आनुपूर्वेण वृत्तं च लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः ददृशे गरुडेनेव ह्रियमाणो महोरगः तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहु संस्तम्भयामास महापरिघसन्निभौ बाहु संस्तम्भयामास महापरिघसन्निभौ ससाद च कपिकट्यां चरणौ सञ्चुकोच च ससाद च कपिकट्यां चरणौ सञ्चुकोच च बाहु संसंवयामास महापरिघसन्निभौ ससाद च कपिकट्यां
चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमान् संहृत्य च भुजौ श्रीमान् तथैव च शिरोधराम् तथैव च शिरोदराम् संहृत्य च भुजौ श्रीमान् संहृत्य च भुजौ श्रीमान् तथैव च शिरोधराम् तथैव च शिरोदराम् तेजः सत्त्वं तथा वीर्यम् तेजः सत्त्वं तथा वीर्यम् आविवेश स वीर्यवान् आविवेश स वीर्यवान् तेजः सत्त्वं तथा वीर्यम् तेजः सत्त्वं तथा वीर्यम् आविवेश स वीर्यवान् आविवेश स वीर्यवान् संहृत्य च भुजौ श्रीमान् तथैव च शिरोदराम् तेजः सत्त्वं तथा वीर्यम् आविवेश स वीर्यवान् मार्गमालोकयन् दूराद् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः ऊर्ध्वं प्रणिहिते क्षणः मार्गमालोकयन् दूराद् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः ऊर्ध्वं प्रणिहिते क्षणः रुरोध हृदये प्राणान् रुरोध हृदये प्राणान् आकाशम् अवलोकयन् आकाशम् अवलोकयन् रुरोध हृदये प्राणान् रुरोध हृदये प्राणान् आकाशम् अवलोकयन् आकाशम् अवलोकयन् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः रुरोध हृदये प्राणान् आकाशम् अवलोकयन् पद्भ्यां दृढमवस्थानम् पद्भ्यां दृढमवस्थानम् कृत्वा स कपिकुञ्जरः कृत्वा स कविकुञ्जरः पद्भ्यां दृढमवस्थानम् पद्भ्यां दृढमवस्थानम् कृत्वा स कपिकुञ्जरः कृत्वा स कविकुञ्जरः निकुञ्जकर्णौ हनुमान् निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः उत्पतिष्यन् महाबलः निकुञ्जकर्णौ हनुमान् निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः उत्पतिष्यन् महाबलः पद्भ्यां दृढमवस्थानम् कृत्वा स कविकुञ्जरः निकुञ्जकर्णौ हनुमान् उत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् इदं वचनमब्रवीत् वानरान् वानरश्रेष्ठ वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् इदं वचनमब्रवीत् यथा राघव निर्मुक्तः यदा राघव निर्मुक्तः शरश्वसन विक्रमः शरश्वसन विक्रमः यथा राघव निर्मुक्तः यथा राघव निर्मुक्तः शरश्वसन विक्रमः शरश्वसन विक्रमः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघव निर्मुक्तः शरश्वसन विक्रमः गच्छेतद् गच्छेतद्वद्गमिष्यामि वद्गमिष्यामि गच्छेतद्वद्गमिष्यामि गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् गच्छेतद्वद्गमिष्यामि गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् न हि द्रक्ष्यामि यदि ताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायां जनकात्मजाम् लङ्कायां जनकात्मजाम् न हि द्रक्ष्यामि यदि ताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायां जनकात्मजाम् लङ्कायां जनकात्मजाम् गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालिताम्
न हि द्रक्ष्यामि यदि ताम् लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन अनेनैव हि वेगेन गमिष्यामि सुरालयम् गमिष्यामि सुरालयम् अनेनैव हि वेगेन अनेनैव हि वेगेन गमिष्यामि सुरालयम् गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः न द्रक्ष्यामि कृतश्रमः यदि वा त्रिदिवे सीताम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः न द्रक्ष्यामि कृतश्रमः अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानम् बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् आनयिष्यामि रावणम् बद्ध्वा राक्षसराजानम् बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् आनयिष्यामि रावणम् सर्वथा कृतकार्योऽहम् सर्वदा कृतकार्योऽहम् येष्यामि सह सीतया येष्यामि सह सीतया सर्वथा कृतकार्योऽहम् सर्वदा कृतकार्योऽहम् येष्यामि सह सीतया येष्यामि सह सीतया बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् सर्वदा कृतकार्योऽहम् येष्यामि सह सीतया आनयिष्यामि बालङ्काम् आनयिष्यामि बालङ्काम् समुत्पाट्य सरावणाम् समुत्पाट्य सरावणाम् आनयिष्यामि बालङ्काम् आनयिष्यामि बालङ्काम् समुत्पाट्य सरावणाम् समुत्पाट्य सरावणाम् एवमुक्त्वा तु हनुमान् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः वानरान् वानरोत्तमः एवमुक्त्वा तु हनुमान् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः वानरान् वानरोत्तमः आनयिष्यामि बालङ्काम् समुत्पाट्य सरावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन उत्पपाताथ वेगेन वेगवान विचारयन् वेगवान् विचारयन् उत्पपाताथ वेगेन उत्पपाताथ वेगेन वेगवान विचारयन् वेगवान् विचारयन् सुपर्णमिव चात्मानम् सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः मेने स कविकुञ्जरः सुपर्णमिव चात्मानम् सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः मेने स कविकुञ्जरः उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानम् मेने स कविकुञ्जरः समुत्पतति तस्मिंस्तु समुत्पतति तस्मिंस्तु वेगाते नगरोहिणः वेगाते नगरोहिणः समुत्पतति तस्मिंस्तु समुत्पतति तस्मिंस्तु वेगाते नगरोहिणः वेगाते नगरोहिणः संहृत्य विटपान् सर्वान् संहृत्य विडपान् सर्वान् समुत्पेतुः समन्ततः समुत्पेतुः समन्ततः संहृत्य विटपान् सर्वान् संहृत्य विडपान् सर्वान् समुत्पेतुः समन्ततः समुत्पेतुः समन्ततः समुत्पतति तस्मिंस्तु वेगाते नगरोहिणः
संहृत्य विटपान् सर्वान् समुत्पेतु समन्ततः समत्तको यष्टिभकान् समस्तको यष्टिभकान् पादपान् पुष्पशालिनः पादपान् पुष्पशालिनः समत्तको यष्टिभकान् समस्तको यष्टिभकान् पादपान् पुष्पशालिनः पादपान् पुष्पशालिनः उद्वहन् ऊरुवेगेन उद्वहन्नूरुवेगेन जगाम विमलेम्बरे जगाम विमलेम्बरे उद्वहन् ऊरुवेगेन उद्वहन्नूरुवेगेन जगाम विमलेम्बरे जगाम विमलेम्बरे समत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेम्बरे ऊरुवेगोद्धता वृक्ष ऊरुवेगो दता वृक्ष मुहूर्तं कपिमन्वयुः मुहूर्तं कविमन्वयुः ऊरुवेगोद्धता वृक्ष ऊरुवेगो दता वृक्ष मुहूर्तं कपिमन्वयुः मुहूर्तं कविमन्वयुः प्रस्थितं दीर्घमध्वानं प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः स्वबन्धुमिव बान्धवाः प्रस्थितं दीर्घमध्वानं प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः स्वबन्धुमिव बान्धवाः ऊरुवेगो दता वृक्ष मुहूर्तं कविमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तदूरुवेगोन्मथिताः तदूरुवेगोन्मथिताः सालाश्चान्ये नगोत्तमाः सालाशान्येन गौतमाः तदूरुवेगोन्मथिताः तदूरुवेगोन्मथिताः सालाश्चान्ये नगोत्तमाः सालाशान्येन गौतमाः अनुजग्मुर्हनुमन्तम् अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम् सैन्या इव महीपतिम् अनुजग्मुर्हनुमन्तम् अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम् सैन्या इव महीपतिम् तदूरुवेगोन्मथिताः सालाशान्येन गौतमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम् सुपुष्पिताग्रैर्बहुभिः सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः पादपैरन्वितः कविः सुपुष्पिताग्रैर्बहुभिः सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः पादपैरन्वितः कविः हनुमान् पर्वताकारो हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः बभूवाद्भुतदर्शनः हनुमान् पर्वताकारो हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः बभूवाद्भुतदर्शनः सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कविः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्थोतये वृक्ष सारवन्तोदये वृक्ष न्यमज्जन् लवणाम्भसि न्यमज्जन् लवणाम्भसि सारवन्तोथये वृक्ष सारवन्तोदये वृक्ष न्यमज्जन् लवणाम्भसि न्यमज्जन् लवणाम्भसि भयादिव महेन्द्रस्य भयादिव महेन्द्रस्य पर्वता वरुणालये पर्वता वरुणालये भयादिव महेन्द्रस्य भयादिव महेन्द्रस्य पर्वता वरुणालये पर्वता वरुणालये सारवन्तोदये वृक्ष न्यमज्जन् लवणाम्भसि भयादिव महेन्द्रस्य पर्वता वरुणालये सनाना कुसुमैकीर्णः सनाना कुसुमैकीर्णः कपिः साङ्कुरकोरकैः कपिः साङ्कुरकोरकैः
स नानाकुसुमैकीर्णः स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः शुशुभे मेघसङ्काशः हद्योतैरिव पर्वतः कद्योतैरिव पर्वतः शुशुभे मेघसङ्काशः शुशुभे मेघसङ्काशः हद्योतैरिव पर्वतः कद्योतैरिव पर्वतः स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः कद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः मुक्त्वा पुष्पाणि ते द्रुमाः विमुक्तास्तस्य वेगेन विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा निवृत्ता सुहृदो यथा अवशीर्यन्त सलिले अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा निवृत्ता सुहृदो यथा विमुक्ता सस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा लघुत्वेनोपपन्नं तद् लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत् विचित्रं सागरे पतत् लघुत्वेनोपपन्नं तद् लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत् विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं कपिवायुसमीरितं द्रुमाणां विविधं पुष्पं द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं कपिवायुसमीरितं लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितम् पुष्पौघेनानुविद्धेन पुष्पौघेनानुविद्धेन नानावर्णेन वानरः नानावर्णेन वानरः पुष्पौघेनानुविद्धेन पुष्पौघेनानुविद्धेन नानावर्णेन वानरः नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः विद्युद्गणविभूषितः बभौ मेघ इवोद्यन्वै बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः विद्युद्गणविभूषितः पुष्पौघेनानुविद्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमाधूतैः तस्य वेगसमाधूतैः पुष्पैस्तोयम् अदृश्यत पुष्पैस्तोयम् अदृश्यत तस्य वेगसमाधूतैः तस्य वेगसमाधूतैः पुष्पैस्तोयम् अदृश्यत पुष्पैस्तोयम् अदृश्यत ताराभिरभिरामाभिः ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् उदिताभिर्वाम्बरम् ताराभिरभिरामाभिः ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् उदिताभिरिवाम्बरम् तस्य वेगसमाधूतैः पुष्पैस्तोयम् अदृश्यत ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् तस्याम्बर
तस्याम्बरगतौ बाहू तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ ददृशा ते प्रसारितौ तस्याम्बरगतौ बाहू तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पञ्चास्याविव पन्नगौ पर्वताग्राद्विनिष्क्रान्तौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पञ्चास्याविव पन्नगौ तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव भवौ श्रीमान् पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवम् सोमिमालं महार्णवम् पिबन्निव भवौ श्रीमान् पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवम् सोमिमालं महार्णवम् पिपासूरिव चाकाशम् पिपासूरिव चाकाशम् ददृशे स महाकपिः ददृशे स महाकविः पिपासुरिव चाकाशम् पिपासुरिव चाकाशम् ददृशे स महाकपिः ददृशे स महाकविः पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवम् पिपासुरिव चाकाशम् ददृशे स महाकविः पिपासुरिव चाकाशम् पिपासुरिव चाकाशम् ददृशे स महाकपिः ददृशे स महाकविः तस्य विद्युत्प्रभाकारे तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः वायुमार्गानुसारिणः तस्य विद्युत्प्रभाकारे तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः वायुमार्गानुसारिणः नयने सम्प्रकाशेते नयने सम्प्रकाशेते पर्वतस्था विवानलौ पर्वतस्ताविवानलौ नयने सम्प्रकाशेते नयने सम्प्रकाशेते पर्वतस्था विवानलौ पर्वतस्ताविवानलौ तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने सम्प्रकाशेते पर्वतस्ताविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले बृहति परिमण्डले पिङ्गे पिङ्गाक्षमुख्यस्य पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले बृहति परिमण्डले चक्षुषी सम्प्रकाशेते चक्षुषी सम्प्रकाशेते चन्द्रसूर्या विवोदितौ चन्द्रसूर्या विवोदितौ चक्षुषी सम्प्रकाशेते चक्षुषी सम्प्रकाशेते चन्द्रसूर्या विवोदितौ चन्द्रसूर्या विवोदितौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्या विवोदितौ मुखं नासिकया तस्य मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ ताम्रया ताम्रमा बभौ मुखं नासिकया तस्य मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टम् सन्ध्यया समभिस्पृष्टम् यथा सूर्यस्य मण्डलम् यथा सूर्यस्य मण्डलम् सन्ध्यया समभिस्पृष्टम् सन्ध्यया समभिस्पृष्टम् यथा सूर्यस्य मण्डलम् यथा सूर्यस्य मण्डलम् मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टम् यथा सूर्यस्य मण्डलम्